जनयदाचनः ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय चक्षसे यो वस्यव तमो रसस्तस्य भाजेते हनः उचिते रोमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मदा वोम आपो जनयदाचुरभिनो मुखा करुत्तृणमायक्षं शतार्षतो दधिक्रावण्णो अकार्षं जिष्णोरस्य वाजनः सुरभिनो मुखा करतृणम् आयक्षं शीतार्षितो दधिक्रावण्णो अकार्षं जिष्णोरस्य वाजनः सुरभिनो मुखा करतृणम् आयक्षं शीतार्षतो दधिक्रावण्णो अकार्षं जिष्णोरस्य वाजनः सुरभिनो मुखा करतृणम् आयक्षं शीतार्षतो शिवतमो ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय चक्षसे यो वस्यव तमो रसस्तस्य भाजेते हनः उसिते रोमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मदा ओम आपो जनयदाचनः ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय चक्षसे यो वस्यव तमो रसस्तस्य भाजेते हनः उसिते रोमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मदा ओम आपो जनयदाचनः ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय चक्षसे यो वस्यव तमो रसस्तस्य भाजेते हनः उसिते रोमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मदा भोम आपो जनयदाचनः पयामे शुक्रमसे ज्योतिरसे च तेजोपि देववसो वितोत्पन्न त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अध्ययना स्नापयामे शुक्रमसे तेजरसे तेजोपि देववसो वितोत्पन्न त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अध्ययना स्नापयामे ओम श्री भवानी शंकर स्वामिने नमः ओम ततः शुद्धोदकम् ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय चक्षसे यो वस्यव तमो रसस्तस्य भाजेते हनः उसिते रोमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मदा ओम आपो जनयदाचनः ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय पोयि साम्यदे वै अन्न दांतो ओम आपो हिष्णोमयो इकड़ा ओम आपो हिष्णोमयो भवस्तानभूजे दधातना वो महेरणाय चक्षसे यो वस्यव तमो रसस्तस्य भाजेते हनः उसिते रोमातरस्तस्मारङ्गमामवः यस्य क्षयाय जन्मदा ओम आपो जनयदाचनः ओम ह्रीं श्री भवानी शंकर स्वामिने नमः ततः शुद्धोदकम् मधुवातरुतायते मधुक्षिरन्ति सिन्धवः माद्वेर्नो भवन्तु नः मधुवातरुतायते मधुक्षिरन्ति सिन्धवः माद्वेर्वः दीर्घः सन्तोषधिः मधुनक्तः मुतोषसे मत्माध्वादिगं रजः सूर्यः अस्तु सूर्यः माद्वेर्गाव भवन्तु नः దీంట్లో పోయి చేతిలో పోయి పోసే చేతిలో పోసే మొత్తం పోసే स्वादुपवस्य जीव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वायवे वरुणाय वायवे बृहस्पतये मधुमामदाभ्यां शर्करया स्नपयामि स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्यां शर्करया स्नपयामि।